श्री गणपति अथर्वशीर्षा हरि ओम। नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् औपश्चात्तात् औपुरस्तात् औत्तरात्तात् औदक्षिणात्तात् औचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दादितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तु जायते सर्वं जगदिदं त्वत्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं वस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरूं गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं कारेण रिद्धम् एतत्तौ मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्तरूपं बिन्दरुत्तररूपं नादः सन्धानं संहिता सन्धिः सहसा गणेशविद्या गणकऋषिः निसृग्गायत्री छन्दः गणपतिर्देवता। ॐ गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तिर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्प कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते सुलम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। एतदर्थौ शीर्षां योधीति स ब्रह्म भूयाय कल्पते स सर्वतः सुखमेधते स सर्वविघ्नैर्न बाध्यते स पञ्चमहापापात् प्रमुच्यते सायमधियानो दिवस्कृतं पापं नाशयति प्रातर्धियानो रात्रि कृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो अपापो भवति सर्वत्र धियानो अपिघ्नो भवति धर्मार्थकाममोक्षं च विन्दति इदम् अथर्वशीर्षमशिष्याय न देयम् यो यदि मोहाद् दास्यति
सपापीयान् भवति सहस्रावर्तनात् यं यं कामधीति तं तमनेन साधयेत् अनेन गणपतिं भिषिञ्चति स वाग्मी भवति चतुर्थ्या मनश्नन् जपति स विद्यावान् भवति स यशोवान् भवति इत्याथर्वणवाक्यं ब्रह्माद्यावरणं विद्यात् न बिभेति कदाचनेति यो दुर्वान् कुरेर्यजति स वैश्रवणोपमो भवति यो लाजिर्यजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यः साध्यसमितिभिर्यजति स सर्वं लभते स सर्वं लभते अष्टौ ब्राह्मणान् सम्यक् गृहीत्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमासन्निधो वा जपत्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते सा सर्वविद् भवति सा सर्वविद् भवति एवं वेद इत्युपनिषत्। ओम शांतिः शांतिः शांतिः। श्री संकटनाशन गणेश स्तोत्रम्। नारद उवाच प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्य मायुः कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पंचमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैस्तानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरः प्रभुः। विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं। जपेत् गणपति स्तोत्रं षड्भिर्मासे फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः। अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। श्रीवक्रतुण्ड गणेश कवचम्। मौलिं महेशपुत्रो व्यात् भालं पातु विनायकः त्रिनेत्रः पातु मे नेत्रे शूर्पकर्णोऽवतु श्रुति हेरम्भो रक्षतु घ्राणं मुखं पातु गजाननः जिह्वां पातु गणेशो मे कण्ठं श्रीकण्ठवल्लभः स्कन्धो महाबलः पातु विघ्नः पातु मे भुजौ करो परशुभृत् पातु हृदयं स्कन्दपूर्वजः मध्यं लम्बोदरः पातु नाभिं सिन्दूरभूषितः जघनं पार्वतीपुत्रः शक्तिनी पातु पाशभृत् जाह्नवी जगतां नाथो जङ्घे मूषकवाहनः पादौ पद्मासनः पातु पादाधो दैत्यदर्पः एकदन्तोग्रतः पातु पृष्ठे पातु गणाधिपः पार्श्वयोर्मोदकाहारो दिग्विदिक्षु च सिद्धिदः वज्रतस्तिष्ठतो वापि जाग्रतः स्वपतोष्णतः चतुर्थी वल्लभो देवः पातु मे भुक्तिमुक्तिदः इदं पवित्रं स्तोत्रं च चतुर्थ्यां नियतः पठेत् सिन्दूररक्तः कुसुमैर्दूर्वया पूज विघ्नपं राजा राजसुतो राजा पत्नी मन्त्री कुलं चलं
तस्यावश्यं भवेद्वश्यं विघ्नराजप्रसादतः समन्त्रयन्त्रं यः स्तोत्रं करे संलिख्य धारयेत् धनधान समृद्धिः स्यात् तस्य नास्त्यत्र संशयः। ऐं क्लीं ह्रीं वक्रतुण्डाय हुं रसलक्षं सदैकाग्र्यः षडन्यासपूर्वकं हुत्वा तदन्ते विविधष्ट द्रव्यं पयोधृतं यं यं कामभिध्यायन् कुरुते कर्म किंचन तं तं सर्वमाप्नोति वक्रतुण्डप्रसादतः। भृगुप्रणीतं यः स्तोत्रं पठते भुवि मानवः भवेद्द्रव्याहतेश्वर्यः स गणेशप्रसादतः। श्रीगणपति अथर्वशीर्षा हरिः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् औपश्चात्तात् औपुरस्तात् औत्तरात्तात् औदक्षिणात्तात् औचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दादितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तु जायते सर्वं जगदिदं त्वत्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं वस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरूं गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं कारेण रिद्धम् एतत्तौ मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्तरूपम् बिन्दरुत्तररूपम् नादः सन्धानं संहिता संधिः सहसा गणेश विद्या गणकऋषिः निसृग्गायत्री छन्दः गणपतिर्देवता। ॐ गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तिर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्प कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये
नमस्तेऽस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। एतदर्थौ शीर्षां योधीति स ब्रह्म भूयाय कल्पते स सर्वतः सुखमेधते स सर्वविघ्नैर्न बाध्यते स पञ्चमहापापात् प्रमुच्यते सायमधियानु दिवस्कृतं पापं नाशयति प्रातर्धियानु रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुञ्जानु अपापो भवति सर्वत्राधियानु अपिघ्नो भवति धर्मार्थकाममोक्षं च विन्दति इदम् अथर्वशीर्षमशिष्याय न देयं यो यदि मोहात् दास्यति स पापीयान् भवति सहस्रावर्तनात् यं यं कामधीति तं तमनेन साधयेत् अनेन गणपतिं भिषिञ्चति स वाग्मी भवति चतुर्थ्या मनश्नं जपति स विद्यावान् भवति स यशोवान् भवति इत्यथर्वणवाक्यं ब्रह्माद्यावरणं विद्यात् न बिभेति कदाचनेति यो दुर्वान् कुरेर्यजति स वैश्रवणोपमो भवति यो लाजिर्यजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यः साध्यसमितिभिर्यजति स सर्वं लभते स सर्वं लभते। अष्टौ ब्राह्मणान् सम्यक् गृहीत्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमासन्निधो वा जपत्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते सा सर्वविद् भवति सा सर्वविद् भवति एवं वेद इत्युपनिषत्। ॐ शान्तिः शान्तिः शान्तिः। श्री संकटनाशन गणेश स्तोत्रम्। नारद उवाच प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्य मायुः कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैस्तानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरः प्रभुः। विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं। जपेत् गणपति स्तोत्रं षड्भिर्मासे फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः। अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। श्रीवक्रतुण्ड गणेश कवचम्। मौलिं महेशपुत्रो व्यात् भालं पातु विनायकः त्रिनेत्रः पातु मे नेत्रे शूर्पकर्णोऽवतु श्रुति हेरम्भो रक्षतु घ्राणं मुखं पातु गजाननः जिह्वां पातु गणेशो मे कंठं श्रीकण्ठवल्लभः स्कन्धो महाबलः पातु विघ्नः पातु मे भुजौ करो परशुभृत् पातु हृदयं स्कन्दपूर्वजः मध्यं लम्बोदरः पातु नाभिं सिन्दूरभूषितः
जघनं पार्वतीपुत्रः शक्तिनी पातु पाशभृत् जाह्नवी जगतां नाथो जङ्घे मूषकवाहनः पादो पद्मासनः पातु पादाधो दैत्यदर्पः एकदन्तोग्रतः पातु पृष्ठे पातु गणाधिपः पार्श्वयोर्मोदकाहारो दिग्विदिक्षु च सिद्धिदः वज्रतस्तिष्ठतो वापि जाग्रतः स्वपतोष्णतः चतुर्थी वल्लभो देवः पातु मे भुक्तिमुक्तिदः इदं पवित्रं स्तोत्रं च चतुर्थ्यां नियतः पठेत् सिन्दूररक्तः कुसुमैर्दूर्वया पूज विघ्नपम् राजा राजसुतो राजा पत्नी मन्त्री कुलं चलं तस्यावश्यं भवेद्वश्यं विघ्नराजप्रसादतः समन्त्रयन्त्रं यः स्तोत्रं करे संलिख्य धारयेत् धनधान समृद्धिः स्यात् तस्य नास्त्यत्र संशयः। ऐं क्लीं ह्रीं वक्रतुण्डाय हुं रसलक्षं सदैकाग्र्यः षडन्यासपूर्वकं हुत्वा तदन्ते विविधष्ट द्रव्यं पयोधृतं यं यं कामभिध्यायन् कुरुते कर्म किञ्चन तं तं सर्वमाप्नोति वक्रतुण्डप्रसादतः। भृगुप्रणीतं यः स्तोत्रं पठते भुवि मानवः भवेद्द्रव्याहतेश्वर्यः स गणेशप्रसादतः। श्रीगणपति अथर्वशीर्षा हरिः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् औपश्चात्तात् औपुरस्तात् औत्तरात्तात् औदक्षिणात्तात् औचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दादितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तु जायते सर्वं जगदिदं त्वत्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं वस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरूं गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं कारेण रिद्धम् एतत्तौ मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्तरूपम् बिन्दरुत्तररूपम् नादः सन्धानं संहिता सन्धिः सहसा गणेशविद्या गणकऋषिः निसृग्गायत्री छन्दः
गणपतिर्देवता। ॐ गङ्गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तिर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते सुलम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। एतदर्थौ शीर्षां योधीति स ब्रह्म भूयाय कल्पते स सर्वतः सुखमेधते स सर्वविघ्नैर्न बाध्यते स पञ्चमहापापात् प्रमुच्यते सायमधियानो दिवस्कृतं पापं नाशयति प्रातर्धियानो रात्रि कृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो अपापो भवति सर्वत्राधियानो अपिघ्नो भवति धर्मार्थकाममोक्षं च विन्दति। इदम् अथर्वशीर्षमशिष्याय न देयं यो यदि मोहात् दास्यति स पापीयान् भवति सहस्रावर्तनात् यं यं कामधीति तं तमनेन साधयेत् अनेन गणपतिं भिषिञ्चति स वाग्मी भवति चतुर्थ्या मनश्नन् जपति स विद्यावान् भवति स यशोवान् भवति इत्यथर्वणवाक्यं ब्रह्माद्यावरणं विद्यात् न बिभेति कदाचनेति यो दुर्वान् कुरेर्यजति स वैश्रवणोपमो भवति यो लाजिर्यजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यः साध्यसमितिभिर्यजति स सर्वं लभते स सर्वं लभते। अष्टौ ब्राह्मणान् सम्यक् गृहीत्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमासन्निधो वा जपत्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते सा सर्वविद् भवति सा सर्वविद् भवति एवं वेद इत्युपनिषत्। ॐ शान्तिः शान्तिः शान्तिः। श्री संकटनाशन गणेश स्तोत्रम्। नारद उवाच प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्य मायुः कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैस्तानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरः प्रभुः। विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं। जपेत् गणपति स्तोत्रं षड्भिर्मासे फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः।
अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। श्रीवक्रतुण्ड गणेश कवचम् मौलिं महेशपुत्रो व्यात् भालं पातु विनायकः त्रिनेत्रः पातु मे नेत्रे शूर्पकर्णोऽवतु श्रुति हेरम्भो रक्षतु घ्राणं मुखं पातु गजाननः जिह्वां पातु गणेशो मे कण्ठं श्रीकण्ठवल्लभः स्कन्धो महाबलः पातु विघ्नः पातु मे भुजौ करो परशुभृत् पातु हृदयं स्कन्दपूर्वजः मध्यं लम्बोदरः पातु नाभिं सिन्दूरभूषितः जघनं पार्वतीपुत्रः शक्तिनी पातु पाशभृत् जाह्नवी जगतां नाथो जङ्घे मूषकवाहनः पादो पद्मासनः पातु पादाधो दैत्यदर्पः एकदन्तोग्रतः पातु पृष्ठे पातु गणाधिपः पार्श्वयोर्मोदकाहारो दिग्विदिक्षु च सिद्धिदः वज्रतस्तिष्ठतो वापि जाग्रतः स्वपतोष्णतः चतुर्थी वल्लभो देवः पातु मे भुक्तिमुक्तिदः इदं पवित्रं स्तोत्रं च चतुर्थ्यां नियतः पठेत् सिन्दूररक्तः कुसुमैर्दूर्वया पूज विघ्नपं राजा राजसुतो राजा पत्नी मन्त्री कुलं चलं तस्यावश्यं भवेद्वश्यं विघ्नराजप्रसादतः समन्त्रयन्त्रं यः स्तोत्रं करे संलिख्य धारयेत् धनधान समृद्धिः स्यात् तस्य नास्त्यत्र संशयः। ऐं क्लीं ह्रीं वक्रतुण्डाय हुं रसलक्षं सदैकाग्र्यः षडन्यासपूर्वकं हुत्वा तदन्ते विविधष्ट द्रव्यं पयोधृतं यं यं कामभिध्यायन् कुरुते कर्म किञ्चन तं तं सर्वमाप्नोति वक्रतुण्डप्रसादतः। भृगुप्रणीतं यः स्तोत्रं पठते भुवि मानवः भवेद्द्रव्याहतेश्वर्यः स गणेशप्रसादतः। श्रीगणपति अथर्वशीर्षा हरिः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् औपश्चात्तात् औपुरस्तात् औत्तरात्तात् औदक्षिणात्तात् औचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दादितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तु जायते सर्वं जगदिदं त्वत्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं वस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं
त्वां शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वां ब्रह्मा त्वां विष्णुस्त्वां रुद्रस्त्वां इन्द्रस्त्वां अग्निस्त्वां वायुस्त्वां सूर्यस्त्वां चन्द्रमास्त्वां ब्रह्मभूर्भुवः स्वरूं गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं कारेण रिद्धम् एतत्तौ मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्तरूपम् बिन्दरुत्तररूपम् नादः सन्धानं संहिता सन्धिः सहसा गणेश विद्या गणकऋषिः निसृग्गायत्री छन्दः गणपतिर्देवता ॐ गङ्गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तिर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्प कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनाम्बरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते सुलम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः एतदर्थौ शीर्षां योधीति स ब्रह्म भूयाय कल्पते स सर्वतः सुखमेधते स सर्वविघ्नैर्न बाध्यते स पञ्चमहापापात् प्रमुच्यते सायमधियानो दिवस्कृतं पापं नाशयति प्रातर्धियानो रात्रि कृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो अपापो भवति सर्वत्र धियानो अपिघ्नो भवति धर्मार्थकाममोक्षं च विन्दति इदम् अथर्वशीर्षमशिष्याय न देयं यो यदि मोहात् दास्यति स पापीयान् भवति सहस्रावर्तनात् यं यं कामधीति तं तमनेन साधयेत् अनेन गणपतिं भिषिञ्चति स वाग्मी भवति चतुर्था मनश्नं जपति स विद्यावान् भवति स यशोवान् भवति इत्यथर्वणवाक्यं ब्रह्माद्यावरणं विद्यात् न बिभेति कदाचनेति यो दुर्वान् कुरेर्यजति स वैश्रवणोपमो भवति यो लाजिर्यजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यः साज्यसमितिभिर्यजति स सर्वं लभते स सर्वं लभते अष्टौ ब्राह्मणान् सम्यक् गृहीत्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमासन्निधो वा जपत्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते सा सर्वविद् भवति सा सर्वविद् भवति एवं वेद इत्युपनिषत् ॐ शान्तिः शान्तिः शान्तिः। श्री संकटनाशन गणेश स्तोत्रम्। नारद उवाच प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्य मायुः कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं
लंबोदरं पंचमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैस्तानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरः प्रभुः विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत् गणपति स्तोत्रं षड्भिर्मासे फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। श्रीवक्रतुण्ड गणेश कवचं मौलिं महेशपुत्रो व्यात् भालं पातु विनायकः त्रिनेत्रः पातु मे नेत्रे शूर्पकर्णोऽवतु श्रुति हेरम्भो रक्षतु घ्राणं मुखं पातु गजाननः जिह्वां पातु गणेशो मे कंठं श्रीकण्ठवल्लभः स्कन्धो महाबलः पातु विघ्नः पातु मे भुजौ करो परशुभृत् पातु हृदयं स्कन्दपूर्वजः मध्यं लम्बोदरः पातु नाभिं सिन्दूरभूषितः जघनं पार्वतीपुत्रः शक्तिनी पातु पाशभृत् जाह्नवी जगतां नाथो जङ्घे मूषकवाहनः पादो पद्मासनः पातु पादाधो दैत्यदर्पः एकदन्तोग्रतः पातु पृष्ठे पातु गणाधिपः पार्श्वयोर्मोदकाहारो दिग्विदिक्षु च सिद्धिदः वज्रतस्तिष्ठतो वापि जाग्रतः स्वपतोष्णतः चतुर्थी वल्लभो देवः पातु मे भुक्तिमुक्तिदः इदं पवित्रं स्तोत्रं च चतुर्थ्यां नियतः पठेत् सिन्दूररक्तः कुसुमैर्दूर्वया पूज विघ्नपं राजा राजसुतो राजा पत्नी मन्त्री कुलं चलं तस्यावश्यं भवेद्वश्यं विघ्नराजप्रसादतः समन्त्रयन्त्रं यः स्तोत्रं करे संलिख्य धारयेत् धनधान समृद्धिः स्यात् तस्य नास्त्यत्र संशयः। ऐं क्लीं ह्रीं वक्रतुण्डाय हुं रसलक्षं सदैकाग्र्यः षडन्यासपूर्वकं हुत्वा तदन्ते विविधष्ट द्रव्यं पयोधृतं यं यं कामभिध्यायन् कुरुते कर्म किंचन तं तं सर्वमाप्नोति वक्रतुण्डप्रसादतः भृगुप्रणीतं यः स्तोत्रं पठते भुवि मानवः भवेद्द्रव्याहतैश्वर्यः स गणेशप्रसादतः। श्रीगणपति अथर्वशीर्षं हरिः ओं नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् औपश्चात्तात् औपुरस्तात् औत्तरात्तात् औदक्षिणात्तात् औचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्
त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दादितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तु जायते सर्वं जगदिदं त्वत्तिष्ठति सर्वं जगदिदं त्वयि लयमिष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं वस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरूं गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं कारेण रिद्धम् एतत्तौ मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्तरूपम् बिन्दरुत्तररूपम् नादः सन्धानं संहिता सन्धिः सहसा गणेश विद्या गणकऋषिः निसृग्गायत्री छन्दः गणपतिर्देवता ॐ गङ्गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तिर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्प कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनाम्बरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते सुलम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः एतदर्थौ शीर्षां योधीति स ब्रह्म भूयाय कल्पते स सर्वतः सुखमेधते स सर्वविघ्नैर्न बाध्यते स पञ्चमहापापात् प्रमुच्यते सायमधियानु दिवस्कृतं पापं नाशयति प्रातर्धियानु रात्रि कृतं पापं नाशयति सायं प्रातः प्रयुञ्जानु अपापो भवति सर्वत्राधियानु अपिघ्नो भवति धर्मार्थकाममोक्षं च विन्दति इदम् अथर्वशीर्षमशिष्याय न देयं यो यदि मोहात् दास्यति स पापीयान् भवति सहस्रावर्तनात् यं यं कामधीति तं तमनेन साधयेत् अनेन गणपतिं भिषिञ्चति स वाग्मी भवति चतुर्था मनश्नन् जपति स विद्यावान् भवति स यशोवान् भवति इत्यथर्वणवाक्यं ब्रह्माद्यावरणं विद्यात् न बिभेति कदाचनेति यो दुर्वान् कुरेर्यजति स वैश्रवणोपमो भवति यो लाजिर्यजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यः साध्यसमितिभिर्यजति स सर्वं लभते स सर्वं लभते अष्टौ ब्राह्मणान् सम्यग्राहीत्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमासन्निधो वा
जपत्वा सिद्धमन्त्रो भवति। महाविघ्नात् प्रमुच्यते, महादोषात् प्रमुच्यते, महापापात् प्रमुच्यते। सा सर्वविद् भवति, सा सर्वविद् भवति। एवं वेद इत्युपनिषत्। ॐ शान्तिः शान्तिः शान्तिः। श्री संकटनाशन गणेश स्तोत्रम्। नारद उवाच प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्य मायुः कामार्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पंचमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैस्तानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरः प्रभुः। विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं। जपेत् गणपति स्तोत्रं षड्भिर्मासे फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः। अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। श्री वक्रतुण्ड गणेश कवचम्। मौलिं महेशपुत्रो व्यात् भालं पातु विनायकः त्रिनेत्रः पातु मे नेत्रे शूर्पकर्णोऽवतु श्रुति हेरम्भो रक्षतु घ्राणं मुखं पातु गजाननः जिह्वां पातु गणेशो मे कंठं श्रीकण्ठवल्लभः स्कन्धो महाबलः पातु विघ्नः पातु मे भुजौ करो परशुभृत् पातु हृदयं स्कन्दपूर्वजः मध्यं लम्बोदरः पातु नाभिं सिन्दूरभूषितः जघनं पार्वतीपुत्रः शक्तिनी पातु पाशभृत् जाह्नवी जगतां नाथो जङ्घे मूषकवाहनः पादो पद्मासनः पातु पादाधो दैत्यदर्पः एकदन्तोग्रतः पातु पृष्ठे पातु गणाधिपः पार्श्वयोर्मोदकाहारो दिग्विदिक्षु च सिद्धिदः वज्रतस्तिष्ठतो वापि जाग्रतः स्वपतोष्णतः चतुर्थी वल्लभो देवः पातु मे भुक्तिमुक्तिदः इदं पवित्रं स्तोत्रं च चतुर्थ्यां नियतः पठेत् सिन्दूररक्तः कुसुमैर्दूर्वया पूज विघ्नपं राजा राजसुतो राजा पत्नी मन्त्री कुलं चलं तस्यावश्यं भवेद्वश्यं विघ्नराजप्रसादतः समन्त्रयन्त्रं यः स्तोत्रं करे संलिख्य धारयेत् धनधान समृद्धिः स्यात् तस्य नास्त्यत्र संशयः। ऐं क्लीं ह्रीं वक्रतुण्डाय हुं रसलक्षं सदैकाग्र्यः षडन्यासपूर्वकं हुत्वा तदन्ते विविधष्ट द्रव्यं पयोधृतं यं यं कामभिध्यायन् कुरुते कर्म किंचन तं तं सर्वमाप्नोति वक्रतुण्डप्रसादतः। भृगुप्रणीतं यः स्तोत्रं पठते भुवि मानवः भवेद्द्रव्याहतेश्वर्यः स गणेशप्रसादतः। श्री गणपति अथर्वशीर्षम्। हरिः ओं। नमस्ते गणपतये
त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् औपश्चात्तात् औपुरस्तात् औत्तरात्तात् औदक्षिणात्तात् औचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दादितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तु जायते सर्वं जगदिदं त्वत्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं वस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरूं गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं कारेण रिद्धम् एतत्तौ मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्तरूपम् बिन्दरुत्तररूपम् नादः सन्धानं संहिता सन्धिः सहसा गणेश विद्या गणकऋषिः निसृग्गायत्री छन्दः गणपतिर्देवता ॐ गङ्गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तिर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्प कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनाम्बरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते सुलम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः एतदर्थौ शीर्षां योधीति स ब्रह्म भूयाय कल्पते स सर्वतः सुखमेधते स सर्वविघ्नैर्न बाध्यते स पञ्चमहापापात् प्रमुच्यते सायमधियानु दिवस्कृतं पापं नाशयति प्रातर्धियानु रात्रि कृतं पापं नाशयति सायं प्रातः प्रयुञ्जानु अपापो भवति सर्वत्राधियानु अपिघ्नो भवति धर्मार्थकाममोक्षं च विन्दति इदम् अथर्वशीर्षमशिष्याय न देयं यो यदि मोहाद्दास्यति स पापीयान् भवति सहस्रावर्तनात् यं यं कामधीति तं तमनेन साधयेत्
अनेन गणपतिं भिषिञ्चति स वाग्मी भवति। चतुर्थ्यामनश्नं जपति स विद्यावान् भवति स यशोवान् भवति। इत्याथर्वणवाक्यं ब्रह्माद्यावरणं विद्यात् न बिभेति कदाचनेति। यो दुर्वान् कुरेर्यजति स वैश्रवणोपमो भवति। यो लाजिर्यजति स यशोवान् भवति स मेधावान् भवति। यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति। यः साध्यसमितिभिर्यजति स सर्वं लभते स सर्वं लभते। अष्टौ ब्राह्मणान् सम्यक् गृहीत्वा सूर्यवर्चस्वी भवति। सूर्यग्रहे महानद्यां प्रतिमासन्निधो वा जपत्वा सिद्धमन्त्रो भवति। महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते। सा सर्वविद् भवति सा सर्वविद् भवति। एवं वेद इत्युपनिषत्। ॐ शान्तिः शान्तिः शान्तिः। श्री संकटनाशन गणेश स्तोत्रम्। नारद उवाच प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यमायुः कामार्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैस्तानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरः प्रभुः। विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं। जपेत् गणपति स्तोत्रं षड्भिर्मासे फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः। अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। श्रीवक्रतुण्ड गणेश कवचम्। मौलिं महेशपुत्रो व्यात् भालं पातु विनायकः। त्रिनेत्रः पातु मे नेत्रे शूर्पकर्णोऽवतु श्रुति। हेरम्भो रक्षतु घ्राणं मुखं पातु गजाननः। जिह्वां पातु गणेशो मे कण्ठं श्रीकण्ठवल्लभः। स्कन्धो महाबलः पातु विघ्नः पातु मे भुजौ। करो परशुभृत् पातु हृदयं स्कन्दपूर्वजः। मध्यं लम्बोदरः पातु नाभिं सिन्दूरभूषितः। जघनं पार्वतीपुत्रः शक्तिनी पातु पाशभृत्। जाह्नवी जगतां नाथो जङ्घे मूषकवाहनः। पादो पद्मासनः पातु पादाधो दैत्यदर्पः। एकदन्तोग्रतः पातु पृष्ठे पातु गणाधिपः। पार्श्वयोर्मोदकाहारो दिग्विदिक्षु च सिद्धिदः। वज्रतस्तिष्ठतो वापि जाग्रतः स्वपतोष्णतः। चतुर्थी वल्लभो देवः पातु मे भुक्तिमुक्तिदः। इदं पवित्रं स्तोत्रं च चतुर्थ्यां नियतः पठेत्। सिन्दूररक्तः कुसुमैर्दूर्वया पूज विघ्नपम्। राजा राजसुतो राजा पत्नी मन्त्री कुलं चलं। तस्यावश्यं भवेद्वश्यं विघ्नराजप्रसादतः। समन्त्रयन्त्रं यः स्तोत्रं
करे संलिख्य धारयेत् धनधान्य समृद्धिः स्यात् तस्य नास्त्यत्र संशयः। ऐं क्लीं ह्रीं वक्रतुण्डाय हुं रसलक्षं सदेकाग्रः षडन्यासपूर्वकं हुत्वा तदन्ते विविधष्ट द्रव्यं पयोधृतं यं यं कामभिध्यायन् कुरुते कर्म किंचन तं तं सर्वमाप्नोति वक्रतुण्डप्रसादतः। भृगुप्रणीतं यः स्तोत्रं पठते भुवि मानवः भवेद्द्रव्याहतेश्वर्यः स गणेशप्रसादतः। श्रीगणपति अथर्वशीर्षा हरिः ओं। नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् औपश्चात्तात् औपुरस्तात् औत्तरात्तात् औदक्षिणात्तात् औचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दादितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तु जायते सर्वं जगदिदं त्वत्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं वस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवः स्वरूं गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितं कारेण रिद्धम् एतत्तौ मनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्तरूपम् बिन्दरुत्तररूपम् नादः सन्धानं संहिता सन्धिः सहसा गणेश विद्या गणकऋषिः निसृग्गायत्री छन्दः गणपतिर्देवता। ॐ गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तिर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पं कर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते सुलम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय
श्रीवरदमूर्तये नमो नमः। एतदर्थौ शीर्षां योधीति स ब्रह्म भूयाय कल्पते, स सर्वतः सुखमेधते, स सर्वविघ्नैर्न बाध्यते, स पञ्चमहापापात् प्रमुच्यते, सायमधियानु दिवस्कृतं पापं नाशयति, प्रातर्धियानु रात्रि कृतं पापं नाशयति, सायं प्रातः प्रयुञ्जानु अपापो भवति, सर्वत्राधियानु अपिघ्नो भवति, धर्मार्थकाममोक्षं च विन्दति। इदम् अथर्वशीर्षमशिष्याय न देयं, यो यदि मोहाद्दास्यति स पापीयान् भवति, सहस्रावर्तनात् यं यं कामधीति तं तमनेन साधयेत्, अनेन गणपतिं भिषिञ्चति, स वाग्मी भवति, चतुर्थ्या मनश्नन् जपति, स विद्यावान् भवति, स यशोवान् भवति इत्यथर्वणवाक्यं। ब्रह्माद्यावरणं विद्यात् न बिभेति कदाचनेति, यो दुर्वान् कुरेर्यजति स वैश्रवणोपमो भवति, यो लाजिर्यजति स यशोवान् भवति, स मेधावान् भवति, यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति, यः साध्यसमितिभिर्यजति स सर्वं लभते, स सर्वं लभते। अष्टौ ब्राह्मणान् सम्यग्राहीत्वा सूर्यवर्चस्वी भवति, सूर्यग्रहे महानद्यां प्रतिमासन्निधो वा जपत्वा सिद्धमन्त्रो भवति, महाविघ्नात् प्रमुच्यते, महादोषात् प्रमुच्यते, महापापात् प्रमुच्यते, सा सर्वविद् भवति, सा सर्वविद् भवति, एवं वेद इत्युपनिषत्। ॐ शान्तिः शान्तिः शान्तिः। श्री संकटनाशन गणेश स्तोत्रम्। नारद उवाच प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं, भक्तावासं स्मरे नित्य मायुः कामार्थसिद्धये, प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं, तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं, लम्बोदरं पञ्चमं च षष्ठं विकटमेव च, सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं, नवमं भालचन्द्रं च दशमं तु विनायकम्, एकादशं गणपतिं द्वादशं तु गजाननं, द्वादशैस्तानि नामानि त्रिसन्ध्यं यः पठेन्नरः, न च विघ्नभयं तस्य सर्वसिद्धिकरः प्रभुः। विद्यार्थी लभते विद्यां, धनार्थी लभते धनं, पुत्रार्थी लभते पुत्रान्, मोक्षार्थी लभते गतिं। जपेत् गणपति स्तोत्रं षड्भिर्मासे फलं लभेत्, संवत्सरेण सिद्धिं च लभते नात्र संशयः। अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत्, तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। श्रीवक्रतुण्ड गणेश कवचम्। मौलिं महेशपुत्रो व्यात्, भालं पातु विनायकः, त्रिनेत्रः पातु मे नेत्रे, शूर्पकर्णोऽवतु श्रुति, हेरम्भो रक्षतु घ्राणं, मुखं पातु गजाननः, जिह्वां पातु गणेशो मे, कण्ठं श्रीकण्ठवल्लभः, स्कन्धो महाबलः पातु, विघ्नः पातु मे भुजौ, करो परशुभृत् पातु, हृदयं स्कन्दपूर्वजः, मध्यं लम्बोदरः पातु, नाभिं सिन्दूरभूषितः, जघनं पार्वतीपुत्रः, शक्तिनी पातु पाशभृत्, जाह्नवी जगतां नाथो
जङ्घे मूषकवाहनः पादो पद्मासनः पातु पादाधो दैत्यदर्पः एकदन्तोग्रतः पातु पृष्ठे पातु गणाधिपः पार्श्वयोर्मोदकाहारो दिग्विदिक्षु च सिद्धिदः वज्रतस्तिष्ठतो वापि जाग्रतः स्वपतोष्णतः चतुर्थी वल्लभो देवः पातु मे भुक्तिमुक्तिदः इदं पवित्रं स्तोत्रं च चतुर्थ्यां नियतः पठेत् सिन्दूररक्तः कुसुमैर्दूर्वया पूज विघ्नपम् राजा राजसुतो राजा पत्नी मन्त्री कुलं चलं तस्यावश्यं भवेद्वश्यं विघ्नराजप्रसादतः समन्त्रयन्त्रं यः स्तोत्रं करे संलिख्य धारयेत् धनधान समृद्धिः स्यात् तस्य नास्त्यत्र संशयः। ऐं क्लीं ह्रीं वक्रतुण्डाय हुं रसलक्षं सदैकाग्र्यः षडन्यासपूर्वकं हुत्वा तदन्ते विविधष्ट द्रव्यं पयोधृतं यं यं कामभिध्यायन् कुरुते कर्म किञ्चन तं तं सर्वमाप्नोति वक्रतुण्डप्रसादतः। भृगुप्रणीतं यः स्तोत्रं पठते भुवि मानवः भवेद्द्रव्याहतैश्वर्यः स गणेशप्रसादतः।